अथ श्रीनारायणकवचम्। ॐ अस्य श्रीनारायणकवचस्य भगवान् श्री वेदव्यास ऋषि अनुष्टुप् छन्दसि श्रीविष्णुपरमात्मा देवता ममाभीष्टसिद्ध्यर्थे श्रीनारायणकवचपाठे विनियोगः। ॐ राजोवाच यया गुप्तः सहस्राक्षः सवाहन् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्य बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्म नारायणात्मकं तथा तथायिनः शत्रून् येन गुप्तजन्मृते। श्रीशुक उवाच वृतः पुरहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माह तदिहैकमनः शृणु। विश्वरूप उवाच जौताङ्घ्रि पाणिराचम्य शपवित्र उदङ्मुखः कृतस्वाङ्गकरण्याशो मन्त्राभ्याम्बागितः शुचिः नारायणमयं वर्म षण्णेह्यद्भय आगते पादयोर्जान्नोरुर्वोरुदरेरित्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादिनिविन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करण्याशं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवाद्यकारान्तमङ्गुल्यङ्गुष्ठपर्वशु नचिद्विदयोङ्कारं विकारमनुमूर्धने षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युज्यन्नकारं सर्वसन्धिषु मकारमष्ट्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपोमूर्तिर्मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेशि चाप पाषाणददानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् फलेषु माया वटुवामनोऽभ्यात् त्रिविक्रमाखे बत विश्वरूपः दुर्गेषु टव्याजिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः विमुञ्चतो यश्च महाट्टहासं दिशो विनेदुर्नपतंश्च गर्भाः रक्षत्वशो माध्वनियज्ञकल्पः शोदंशयोन्नीतधरोवराः रामो त्रिकूटे शतविप्रभाषे षड्लक्षमणोऽभ्यात् भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरस्तहासात् दत्तस्त्वयोगादथ योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाद्वयस्तीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्थान्तरात् कूर्मो हरिर्मां निरयादशेषात् अन्वन्तरिर्भगवान् पार्थुपथ्यात् द्वन्द्वात् भयादृशभो निर्जितात्मा यज्ञस्य लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलेः कालमलात् प्रपातो धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आशङ्गपमात्तवेणो नारायण प्राण उदात्त शक्तिः मध्यान्दिने विष्णुरिन्द्रपाणिः देवोपराह्णे मधुग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे ऋषिकेश उतार्धरात्रे निशीथ एको बत पद्मनाभः त्रैवत्सधाम पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरोऽभ्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानतिग्मनेमि प्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिषण्यमाशु कक्षं यथा वातसखो हुताशः गदे शनिस्पर्शन विस्फुलिङ्गे निस्पिण्डि निस्पिण्डिजितप्रियासि कुष्माण्डवैनायक यक्षरक्षो भूतग्रहांश्चूर्णयच्चूर्णयारीन् त्वं यादुधान प्रमथ प्रेतमात्री पिशाच विप्राग्रहघोरदृष्टीन् धरेन्द्रविद्रावय कृष्णपूरितो भीमशोणोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि बलारिसैन्यमीश प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मञ्चतचन्द्रछादय द्विषामघोनां हरपापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रीभ्यो भूतेभ्यो एव वा सर्वाण्येतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संख्यं सद्यो येन श्रेयः प्रतीपकाः
गरुडो भगवान् स्तोत्रस्तुभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्षेरस्वनामभिः सर्वापद्भ्यो हरेर्नामरूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषण यथा हि भगवानेव वस्तुतः सदसच्चयत् तत्तेनानेन सर्वे यान्तु न समुपद्रवाः एतैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदीक्षिदिक्षूर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यस्यञ्जसायेन दंशितो शूरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृश्यत् सद्यः साधुसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौष्वामरुधन्वनीं तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रिभिर्वृतो यत्र द्विचक्षयः गगनान्यपतात् सद्यः सविमानहेवाक्षिराः सवालकिल्यवचनादस्थिन्यादाय विस्मितः प्राच्य सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं चिरुणयात् काले योधारति चाद्रिता तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृदेशुरान् जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोत्सवः। हरे नमः।